ओ श्रीमहागणपतये नमः हरि ओं नितनपतये नमः नितनपतान्तिकाय नमः ऊर्वाय नमः ऊर्ध्वलिङ्काय नमः हिरण्याय नमः हिरण्यलिङ्काय नमः सुवर्णाय नमः स्वर्णलिङ्काय नमः दिव्याय नमः दिव्यलिङ्काय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्काय नमः शिवाय नमः शिवलिङ्काय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्ाय नमः परमाय नमः परमलिङ्काय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गगुम्ताभयति पाणिमन्द्रं पवित्रं तत्योजातं ब्रवचामि सत्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्म मां भवोत्पवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविघरनाय नमो फलविघरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतधमनाय नमो मनोन्मनाय नमः अघोरेभ्यो अधघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते हस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमि धन्नो रुद्रप्रजोतयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मनोतिपतिर्ब्रह्मासि ब्रह्मा भोमे हस्तु सदासि भों नमो हिरण्यभागवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः ऋदकं सत्यम्बरब्रह्मपुरुषं कृष्णपिङ्गलम् उद्भरेतुं विरूपाक्षं विश्वरूपाय वै नमो नमः सर्वो वैरुद्रत्तस्मै रुद्राय नमो हस्तु पुरुषो वैरुद्रः सन्महो नमो नमः विश्वं बोदं भुवनच्चित्रं बहदाजातं जयामानं यद् सर्वो एष रुद्रत्तस्मै रुद्राय नमो हस्तु कद्रुद्राय प्रदेतसे प्रथेतसे मीरुट्टमाय दव्यसे वोचेम हृते सर्वैष रुद्र तस्म रुद्रा नमो हस्त ओंभ्रस्थ शिवाय नमः